तर्हि वयं मङ्गलाचरणं कुर्मः। विश्वानि देवसवितर्दुरितानि परासुव भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमो शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। श्रौत्रार्हन्ति जनै पुण्यैर्महर्षिभिर्हरदिवन्तोष्टुयमानोऽप्यगुणो विप्रविजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः भगवद्भ्यः श्रोतृभ्यः नमः। अस्तु, अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्म। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 12 पाठः नैव 11 पाठः पदपाठः प्रवृत्तः। अस्मिन् 11 पाठे दर्शयामि। तत्र आदौ तावत् विगतपाठे आरब्धं यद्वार्तिकं किं चरिचलिपतिवदीनां वा त्वमच्याचाभ्यासस्य इति वक्तव्यम् इति पठितम्। आगागमस्य दीर्घत्वसामर्थ्यात् अभ्यासहरस्वः हलादिशेष इति तु विगतपाठे पठितमासीत्। अस्य अन्यानि उदाहरणानि गते पाठे साधितानि, यथा चलाचलः पतापतः पदावदः। ततः अन्यदपि वार्तिकं पठितम् अन्तेर्घ। महोदय भवतः ध्वनिः सम्यक् न श्रूयते। एवं वा? अस्तु अस्तु, एकक्षणम् एकक्षणम्। सम्यक् न श्रूयते महोदय। एकक्षणं महोदय, प्रतीक्षामहे। आं महोदय, अधुना श्रूयते वा? श्रूयते, भवान् पश्यतु। श्रूयते परन्तु सम्यक् न श्रूयते खलु? अधुना सम्यक् अस्ति महोदय। अधुना सम्यक् अस्ति खलु? अधुना स्पष्टमस्ति। अस्तु अस्तु, पश्यामः पश्यामः, कदाचित् चलेत् वा। यतर्न श्रूयेत अनुक्षणं वदतु, पश्यामः। ततः हन्तेर्घत्वं च इति वार्तिकं पठितम्। घत्वम् अभ्यासस्य उत्तरस्य तु अभ्यासाच्च इति कुत्वम्। द्वित्वं यदा कृतं तदा प्रथमस्य हन् इति एतावतः समुदायस्य हकारस्य कुत्वं वार्तिकेन भवति, ततः परतः विद्यमानस्य हकारस्य कुत्वं तु अभ्यासाच्च इत्यनेन सूत्रेण भवति इति पठितम्। घनाघनः इति उदाहरणं साधितम्। तदनन्तरम् अन्यत् वार्तिकं पठितं पाटेर्निलुप्तोक्तदीर्घश्चाभ्यासस्य इति। पाटुपटः इति उदाहरणं तत्र साधितम्। अभ्यासस्य ऊक् इति उदाहरणम्। ऊक् इति आगमः अत्र कृतः, अन्यत् कार्यं तु पूर्ववदेव दृष्टः, द्वित्वम् इत्यादिकम्। ततश्च पाठेर्णिलुक् इत्यभियुक्तं पठधातुः णे लुक् भवति। अभ्यासस्य सत्यं सत्यम्, अभ्यासस्य दीर्घः अपि एतेनैव क्रियते।
सत्यम्। दीर्घश्च अभ्यासस्य पाटु पठः। एवञ्च पक्षे चरः चलः पतः वदः हनः पाठः इमानि अपि रूपाणि भवन्ति। तदनन्तरं पूर्वं पठितं सूत्रमत्र स्मारितं रात्रेः कृतिविवक्षा। कृति परतः रात्रिशब्दस्य विकल्पेन मुम् आगमः भवति इति स्मारितं। रात्रिञ्चरो रात्रिचरः इति उदाहरणद्वयं तत्र निर्मितम्। एतावान् विषयः गते पाठे पठितः अस्माभिः। एषः 11 पाठः प्रवृत्तः आसीत्। अधुना अस्माकं क्रमे 12 पाठः आरब्धः भवति। तत्र अग्रिमं सूत्रं पठनीयमस्ति। क्षणमेकम्। अग्रिमं सूत्रं भवति इगुपधज्ञा प्रीकिरः कः इति। सूत्रस्य पदच्छेदं पश्येम। अत्र सूत्रे इगुपधज्ञा प्रीकिरः इति एकं पदं वर्तते। इदं पञ्चम्यन्तं पदमस्ति। पञ्चमी विभक्तेः एकवचनान्तम् अस्ति। कः इति प्रथमान्तं वर्तते। प्रथमाविभक्तेः एकवचनान्तम् अस्ति। विग्रहः कथं करणीयश्चेत् इक् उपधा यस्य सः इगुपधः। इक् प्रत्याहारे के वर्णाः अन्तर्भवन्ति तद् भवन्तः जानन्ति। समीचीनम्। इगुपधश्च न्याश्च इगुपधश्च ततश्च प्रीच कृ च कृ विक्षेपे इगुपधज्ञा प्री किर् इति समाहारद्वन्द्वः भवति। अस्य एव पञ्चमी विभक्तेः एकवचने इगुपधज्ञा प्रीकिरः इति भवति। यथा जगतशब्दस्य जगतः तद्वत् इगुपधज्ञा प्रीकिर् एतस्य इगुपधज्ञा प्रीकिरः इति पञ्चमी विभक्तेः एकवचने। कीरः कथं भवति महोदय? कृ अस्ति किल? कृ इति अस्ति, तस्य सुप्रत्ययः वस्तुतः ततः परम् एकं कार्यम् अत्र इतोपि भवति। एकं सूत्रमस्ति ऋत इद्धातोः। ओ रुते धातु कृ इति अस्ति किल? इकारः भवति। रु इत्यस्य स्थाने इर् इति इकारः भवति न? तत् उरन् रपरः इत्यनेन तत्र रेपः परे आगच्छति। सत्यं समीचीनम्। सत्यं अस्तु अस्तु। ऋकारान्तस्य धातोः अङ्गस्य इकारादेशः भवति तावदेव। अतः अस्तु। अतः रेफान्तः एषः शब्दः लब्धः भवति। तर्हि धातोः प्रत्ययः परश्च एते त्रयः अधिकाराः अत्र सम्बद्धाः भवन्ति एव। सूत्रार्थः उच्यते एभ्यः कः स्यात्। नाम सूत्रे परिगणितेभ्यः धातुभ्यः क इति प्रत्ययः। एषः यद्यपि किम् इति शब्दं स्वीकुर्मः तर्हि एषः प्रश्नः अपि भवितुमर्हति। एभ्यः कः स्यात्। नाम कः स्यात् नाम अस्य उत्तरमस्ति कः स्यात् इत्येव उत्तरमस्ति। अतः वस्तुतः एतत्तु किं शब्दः नास्ति, किं शब्दस्य प्रथमान्तं नास्ति, परन्तु
क इति प्रत्ययस्य अकारान्तस्य प्रथमान्ततया अत्र पाठः अस्ति कः इति। क इति प्रत्ययः विद्यमानस्य क इति वर्णस्य इति संज्ञा भवति लशक्वतद्धिते इत्यनेन। तस्य लोपः इत्यनेन लोपः च भवति अ इति अवशिष्यते। समीचीनम्। इदानीम् उदाहरणानि पश्यामः। इगुपधेभ्यः धातुभ्यः कप्रत्ययस्य चत्वारि उदाहरणानि ददामि, पश्यन्तु। तत्र क्षिपति इति क्षिपः इति कथयति। अत्र धातुः भवति क्षिप इति। समीचीनं। तस्य वस्तुतः एकक्षणं क्षिपक्षेपणे वा अथवा कस्मिन् अर्थे? प्रेरणे, प्रेरणार्थं। तद् क्षेपणम् अपि एकं प्रेरणमेव। एतादृशाः अर्थाः अत्र भवन्ति। अतः यः क्षिपति सः क्षिपः भवति। तर्हि अत्र क्षिप इति धातोः क्षिक्षिप इति यः धातुः अस्ति सः अस्ति इगुपधः। तस्य उपधा इक् अस्ति। अतः इगुपधः इगुपधः तस्मात् धातोः कप् प्रत्ययः भवति। क एतस्य अ अवशिष्यते। क कित् अस्ति इत्यतः पुगन्तलघुपधस्य च इत्यनेन प्राप्यमाणः लघुपदगुणः बाधितः भवति ङिति च इत्यनेन सूत्रेण। अत एव कप् प्रत्ययस्य कित्करणस्य प्रयोजनम् अस्ति। क्षिपः, यः क्षेपणं करोति सः क्षिपः। कर्तृर्थे एषः प्रत्ययः। एवमेव लिखः, यः लिखति सः लिखः। क्षम्यतां महोदय, तत्र क्षिपः इत्यस्य रूपसिद्धिः पुनः वक्तुं शक्नोमि। तदेव। क्षिपः क हरि ओम्, शब्दः न श्रूयते। एकक्षणं, क्षणमेकम् आगच्छामि। श्रूयते वा महोदय? लक्ष्मण महोदय, श्रूयते? महोदय श्रूयते वा? श्रूयते वा? महोदय, श्रूयते वा? म्यूट् मध्ये आम् आम् श्रूयते, परन्तु भवान् तु म्यूट् मध्ये अस्ति क्षन्तव्य, तदेव दृश्यते। अहम् उक्त्वा गतः, परन्तु तद् भवद्भिः न श्रुतं स्यात्, नेट्वर्क् ओके समस्या। ओके। मध्ये तत् दूरवाणी आगता, तत्र किं जायते नाम अहं दूरवाणीतः इदानीं इण्टर्नेट् चालयन् अस्मि खलु। सत्यम्। ओ अस्तु, क्लेशः अस्तु, अवगतं महोदय। तत्र ककारस्य लोपः भवति, अतः क्षिप् योगः आ इति भवति, क्षिपः इति भवति किल? आमाम्। अस्तु तत्र अस्तु, मया अवगतम्। उक्तमासीत् खलु अहं श्वः तत्र शलाकास्पर्धार्थं गच्छामि इति अहं समूहेन सूचितवान् अस्मि। हा, समूहजनेभ्यः भवद्भ्यः सर्वेभ्यः सूचना दातव्या अस्ति। अतः तद् अधुनापि भवतोः कृते अपि सूचयन् अस्मि। न कदाचित् उक्तमासीत् वा न स्मरामि। अस्तु, चिन्ता नास्ति। तर्हि तदर्थम् एकः जनः दूरवाणीं कृतवान्, श्वः मिलित्वा गच्छामः इति। अस्तु, एकः अन्यः कार्यकर्ता अपि इतः गमिष्यति। अस्तु महोदय। तर्हि प्रकृतमनुसरामः। क्षिपः
हा, क्षिपः इति अवगतं खलु महोदय? आम् अवगतं महोदय। अवगतम् अवगतम्। आमाम्। एवमेव लिखः इत्यपि भवति। लिख अक्षरविन्यासे इति धातुः अस्ति। लेखनार्थे एषः धातुः भवति। तर्हि लिख धातोः तत्र कप् प्रत्ययः भवति। कप् प्रत्ययस्य अ अवशिष्यते। लिख अ, पुनश्च अत्र लघुपदगुणः न भवति। नीति च इति निषेधकारणं लिख। अतः यः लिखति सः लिखः भवति। समीचीनम्। एवमेव बुध अवगमने इति अस्ति कश्चन धातुः। सोऽपि इगुपधः एव अस्ति। यथा क्षिप लिख इति धातुद्वयमपि इगुपधम् अस्ति, तद्वत् बुध इत्यपि इगुपधः अस्ति। यतः अस्य उपधः इक् अस्ति, सः अस्ति उ। किमपि नास्ति यत् नाम तत्र बोधति इति बुधः, नाम यः अवगच्छति सः बुधः। तर्हि बुध धातोः कप् प्रत्ययः पूर्वदेव, गुणप्राप्तिः तस्य च निषेधः, गुणस्य च निषेधः, बुधः इत्येव भवति। ततः इतोपि एकम् उदाहरणं ददाति। कृशः, कृशतनूकरणे इति धातुः भवति। कृश इति धातोः कप् प्रत्ययः भवति, तस्य अ अवशिष्यते। कृश अ मेलयामश्चेत् कृश, अत्रापि लघुपदगुणः न भवति। नीति च इति कारणम्। यदि एषः क कित् न स्यात् तर्हि तु क्षेपः, लेखः, बोधः, कर्षः इत्यादीनि अनिष्टानि रूपाणि स्युः। यद्यपि लेखः इत्यपि सिद्ध्यति, परन्तु अन्येन प्रत्ययेन अन्यस्मिंश्च अर्थे तद् अग्रे ज्ञास्यते। लेखनमेव लेखः, तत्र घञ् प्रत्ययः भावार्थे। ते परन्तु तेऽपि लेखः इत्यादयः प्रयोगः, बोधः इत्यपि अस्ति। क्षेपः इत्यपि कदाचित् स्यात्, परन्तु तत्र प्रत्ययः अपि भिन्नः भवति, अपि च अर्थः अपि भिन्नः भवति। अत्र तु कर्तृर्थे अस्ति मान्यः। मन्ये इमानि उदाहरणानि स्पष्टानि स्युः। इगुपधेभ्यः कप्रत्ययस्य क्रमशः चत्वारि उदाहृतानि। एतानि उदाहृत्य अधुना इगुपधोदाहरणानि उदाहृत्य अधुना ज्ञाधातुं स्वीकुर्मः। इगुपधानन्तरं किमस्ति सूत्रं? ज्ञा। ज्ञः त्रिकोऽर्थः जानाति इति ज्ञः, ज्ञा अवबोधने इति धातुः। जानाति इति ज्ञः, तर्हि ज्ञाधातोः कप् प्रत्ययः भवति। कप् प्रत्ययस्य अ अवशिष्यते। आतो लोप इति च इत्यनेन सूत्रेण ज्ञा इत्यत्र विद्यमानस्य आकारस्य लोपः भवति। ज्ञ आ ज्ञ, ततः सुप्रत्ययः सस्य ऋत्विसर्गे सति ज्ञः इति रूपं सिद्धं भवति। बुध इति एकक्षणं बुधविषये किञ्चित् अन्येऽपि धातवः द्रष्टव्याः। बुध अवगमने भुवादिगणस्थः अपि स्वीकर्तुं शक्यः। बुधिर्बोधने इत्यपि अस्ति। बुध अवगमने अस्थः दिवादिगणस्थः एते अस्तु। एते महोदय एते कर्त्रार्थे अस्ति वा कर्मार्थे अस्ति वा? के एते शब्दाः लेखः, बुधः, कृशः एतत् कर्तृ कर्त्रार्थे कथं जानीमः? तत्र तु कृत् प्रत्ययः न कृत् नास्ति, नुस् पृच्छम्। एकक्षणम्। आं महोदय, कुतः संशयः? कर्त्रार्थे अस्ति वा कर्मार्थे अस्ति वा इति संशयः। नैव, कर्मार्थे कथं भवति? कर्मार्थे तु कृत्याः भवन्ति,
भाव तयोरेव कृत्यक्तखलर्थाः नाम अस्तु भावकर्मणोः एव अर्थयोः कृत्यक्तखलर्थाः भवन्ति। तर्हि तद्विहाय अन्ये कृतप्रत्ययास्तु कर्तरि कृत् इत्यनेन कर्तृर्थे एव भवन्ति। अस्तु ओके एतत् तु कर्तृते भवति इति अस्तु कर्तरि कृत् ओके अस्तु महोदय अतः क्षिपः नाम कर्तरि क्षेपणक्रियायाः कश्चन कर्ता, कर्ता लिखः नाम अस्ति लेखनक्रियायाः कश्चन कर्ता, बुधः नाम बोधक्रियायाः कश्चन कर्ता। एवं कृशः इत्यत्रापि एवं ज्ञः कृशः नाम तनुकरणक्रियायाः कश्चन कर्ता, ज्ञः नाम ज्ञानक्रियायाः कश्चन कर्ता इति भावः। स्पष्टं महोदय? आं महोदय स्पष्टमस्ति अग्रे उच्यते प्रीधातुः अपि अस्ति खलु, तस्य उदाहरणं दत्ति प्रियः, प्रीणातीति प्रियः इति। नाम यः प्रीणाति, अत्र धातुः भवति प्रीय तर्पणे। तर्पणं नाम तृप्तिः। स्वव्यवहारेण स्वकीयेन केनापि व्यवहारेण यः तृप्तिं जनयति, सन्तृप्तिं जनयति, सः प्रियः भवति। तर्हि प्री इति धातोः, प्रीयतर्पणे इति धातुः भवति, तस्य प्री इति अवशिष्यते, कप्रत्ययः भवति। प्री क, क एतस्य अ अवशिष्यते, प्री अ इत्यवस्थायाम् अत्र सार्वधातुकारधातुके इत्यनेन गुणः प्राप्तः, परन्तु क्ङिति च इत्यनेन निषेधः क्रियते। ततः अचिष्णुधातुब्रुवान् योर्यङुवङु इत्यनेन सूत्रेण प्री इत्यत्र विद्यमानस्य ईकारस्य इयङ् इति आदेशः क्रियते। इयङः इय इति अवशिष्यते। तर्हि प्र इय अ मेलयामश्चेत् प्रिया जायते, सुप्रत्ययः सस्य रूपे विसर्गे प्रियः। तर्हि प्रणयक्रियायाः कर्ता प्रियः इत्यर्थः। समीचीनम्। अग्रिमम् उदाहरणं पश्यन्तु। किरति इति किरः अन्तिमः धातुः भवति सूत्रे कृ विक्षेपे इति। समीचीनम्। विक्षेपार्थकः एषः धातुः। अ, तर्हि कृ धातोः कप्रत्ययः, कप्रत्ययस्य अ अवशिष्यते ऋत इद्धातोः इत्यनेन सूत्रेण, उरण्रपरः इत्यनेन च सूत्रेण ऋ इत्यस्य स्थाने इर् इति क्रियते। अतः क इर् अ इति एवं मेलनेन किरा इति जायते। ततः सुप्रत्ययः किरः इति उदाहरणं सिद्धं भवति। समीचीनम्। इमानि उदाहरणानि। अधुना अत्र पठितं सिद्धान्तम् अपि स्मारयन् अस्ति। कथय महोदय अ- अ- हा क्षम्यतां तत्र अधोभागे किञ्चित् गन्तुं शक्नोति वा तत्र तत्त्वबोधिनी व्याख्यानं व्याख्यायां वा दर्शयितुं तत्त्वबोधिनी वा? आम् आम् आं सत्यं तत्र किम् अस्ति समाहारद्वन्द्वे तु नपुंसकह्रस्वत्वे सति त्वं न स्यात् ज्ञा इति किम् अस्ति अत्र न अवगतम् एकक्षणम्। इकोपधायस्य संज्ञा बोधने प्रीतपणिक्षेपे येषां द्वन्द्वे व्यत्ययेन पञ्चम्येकवचने कृशशब्दस्य धात्वनुकरणत्वेन प्रकृतिवदनुकरणमित्या इति अतिदेशात् ऋत् इति धातोः इत्थम्। एकक्षणम्। अत्र अहं चिन्तयामि एवं प्रीतिः कृशः, कृश इत्यपि अस्ति खलु, उपरि गच्छामि।
कृशः इति तु इगुपधस्य उदाहरणं स्वीकृतम्। तत्र लिख बुध कृश न सर्वे वदामि युगपदस्य उदाहरणमेव सन्ति किल तत् ते वदामि नास्ति। वदामि वदामि अस्तु। आदौ कः सम्बन्धः इति क्रमेण अत्र पठनीयं। ज्ञा अवबोधने प्रियतर्पणे कृ विक्षेपे। अस्तु येषाम् इतरेतरयोगद्वन्द्वे एतेषाम् इतरेतरयोगद्वन्द्वः यदा कृतः तदा अत्र तु सूत्रे समाहारद्वन्द्वः नास्ति। एकक्षणम् इतरेतरयोगद्वन्द्वे व्यत्ययेन पञ्चम्येकवचने कृ शब्दस्य अच्छा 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 कृष शब्दस्य न कृ शब्दस्य अहं सम्यक् न पठन् अस्तु कृ शब्दस्य पश्यन्तु एतेषाम् इतरेतरयोगद्वन्द्वः यदि क्रियते ज्ञा प्रीकृ इति खलु भविष्यति आम् आम् धात्वनुकरणत्वेन अच्छा अच्छा ठीक है प्रकृतिवदनुकरणम् इत्यतिदेशात् ऋति धातु इति इत्थं सम्यक् हा इदानीं प्रौढः विषयः अस्ति किञ्चित् वदामि भवत्या जिज्ञासा उपस्थापिता इति कृत्वा अस्तु लिखित्वा महोदय लिखित्वा कृपया वदतु। वदामि वदामि अत्र पश्यन्तु प्रीग्रह इगुपधज्ञ इगुपधज्ञ एकक्षणं प्री कृ ओ, कृ क्षणं प्री कृ एतेषाम् अत्र इतरेतरयोगद्वन्द्वः अस्ति। अत्र एकः विषयः आदौ कः अवगन्तव्यः इति चेत् इगुपध इति तु अस्ति एकं शब्दरूपम्। अस्तु। एतेपि शब्दरूपभूताः एव सन्ति परन्तु एते धातवः अपि सन्ति। के सन्ति? धातवः धातवः अपि सन्ति। सत्यम्। यदा एतेषाम् अस्माभिः इतरेतरयोगद्वन्द्वः कृतः तदा एतेषाम् इदानीं धातुत्वं नास्ति। एतत् समग्रमपि पदम् अधुना प्रातिपदिकं सम्पन्नम्। समासः अस्ति खलु आम् अर्थात् सत्यम्। कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण अस्य अधुना प्रातिपदिकत्वम् अस्ति। सम्यक् आम् महोदय। यदि इदं प्रातिपदिकं सम्पन्नम् तर्हि ऋत इद्धातोः इत्यनेन सूत्रेण अस्य ऋ वर्णस्य इर् इति आदेशः न स्यात्। ओ धातुः नास्ति इति कारणात् किल। तर्हि ओ तत्र अस्तु। उपायः उच्यते यत् प्रकृतिवत् अनुकरणम् अत्र पश्यतु येषाम् इतरेतरयोगद्वन्द्वे व्यत्ययेन व्यत्ययः एकः यथा बहुलं भवति खलु तथैव एकः व्यत्ययः अपि अस्ति। तस्य पञ्चदशाधिकाः अर्थाः सन्ति अग्रे वैदिकप्रक्रियायां पठिष्यति। व्यत्ययद्वारा पञ्चम्येकवचने नाम पञ्चमीविभक्तेः एकवचने कृशब्दस्य वस्तुतः अत्र इतरेतरयोगद्वन्द्वः चेत् कृ इति भवेत्। कृ इति दीर्घऋकारः। दोषः अस्ति तत्र। धात्वनुकरणत्वेन नाम धातोः अनुकरणं क्रियते अत्र प्रकृतिवद अनुकरणम् इत्यतिदेशात् इदानीं वदामि एका परिभाषा अस्ति न्यायः अस्ति प्रकृतिवदनुकरणं भवति इति।
नाम क्वचित् शास्त्रीयं कार्यं कर्तुम् अथवा धातूनां निर्देशं कर्तुं प्रातिपदिकानां वा निर्देशं कर्तुं शब्दस्य या मूलप्रकृतिः अस्ति तस्याः प्रकृतेः अनुकरणं क्रियते। अत्र नाम इगुपधः इगुपधज्ञा प्रीकृ इति यद्यपि प्रातिपदिकं निर्मितं प्रातिपदिकं जातम् अस्ति इतरेतरयोगद्वन्द्वात्, परन्तु अत्र अस्य प्रातिपदिकस्य एकदेशभूतस्य ऋ इत्येतस्य ऋत् इद्धातोः इत्यनेन सूत्रेण इर् इति आदेशः यदि कर्तव्यः तर्हि कृ इति यदा धातुः आसीत् धातुत्वसमये तस्य यः गुणधर्मः या च आकृतिः अस्ति सः गुणधर्मः सा एव आकृतिः अत्र प्रातिपदिकत्वे आनीयते, अनुक्रियते, तस्याः अनुकरणं क्रियते। अतः अस्य मूलप्रकृतिः धातुत्वम् अस्ति। कस्य? कृ इत्येतस्य, प्री इत्येतस्य अपि ज्ञा इत्येतस्य मूलप्रकृतिः अस्य धातुरूपा एव अस्ति, परन्तु शास्त्रीयं कार्यं कर्तुम् अथवा धातूनां निर्देशादिकं कर्तुं तत्र तस्य मूलप्रकृतेः अनुकरणं क्रियते। साक्षात् तद्वत् न भवति, परन्तु अनुकरणं क्रियते। तर्हि मूलप्रकृतिः तु अत्र धातुरूपा अस्ति, द्रष्टुम् एवमेव अस्ति, परन्तु धर्मः भिन्नः अस्ति। यदा पृथक्तया कृ इति अस्ति तदा एषः धातुः भवति, यदा समाहारद्वन्द्वे इतरेतरयोगद्वन्द्वे एषः कृ इति धातुः मिलितः तदा इदं प्रातिपदिकम् अस्ति। अतः प्रातिपदिकस्य एकदेशभूतः अयं कृ इति धातुः ऋत इद्धातोः इत्यनेन इर् इति आदेशं कर्तुं धातुवत् भवति, नाम तस्मिन् धातुत्वम् आगच्छति। धातुत्वस्य अनुकरणम् अत्र कुर्मः, तत् अनुकृतं धातुं पुरस्कृत्य एव अत्र इर् इति आदेशं कुर्मः इति अस्ति। एतावतः पङ्क्तेः आशयः तत्त्वबोधिनीकारस्य इत्यस्ति। उत्तममस्ति। परन्तु तत्र अग्रे तु वदामि, अग्रे वदामि। इतरेतरद्वन्द्वः नास्ति किल, समाहारद्वन्द्वः अस्ति किल? पश्यामः कदाचित् एकक्षणम्। हाँ, मया इतरेतरयोगद्वन्द्वः यदि उक्तः सः दोषः समाहारद्वन्द्वः यदि उक्तः तर्हि मया इतरेतरयोगद्वन्द्वः उक्तः वा समाहारद्वन्द्वः उक्तः खलु? तर्हि अधुना तु इतरेतरद्वन्द्वः उक्तः, हाँ, पूर्वं तु तर्हि अस्तु, समाहारः। चिन्ता नास्ति। यदि समाहारः अस्ति तर्हि परिष्कुर्मः। तत्र इतरेतरयोगद्वन्द्वं त्यजामः, समाहारमेव स्वीकुर्मः तत्त्वबोधिनीकारस्य युक्तिं पुरस्कृत्य। अग्रे तत्र तु एकवचने अस्ति इति कारणात् तत्र विभुपदज्ञा कीरः अस्ति इति कारणात् षष्ट्यन्तं पदमस्ति किल तत्र? तत् समाहारः पञ्चम्यन्तं समाहारः ओ, एव ग्राह्यः, परन्तु एषः किं अस्तु। कथयितुम् इच्छति पश्यामि। अस्तु, बहुवचने नास्ति वा? यदि इतरेतरद्वन्द्वः अस्ति तत्र बहु। समाहारद्वन्द्वे तु हम्म, नपुंसकहरस्वत्वे सति इत्थं न स्यात्। आमां, यदि अत्र समाहारद्वन्द्वः स्वीकृतः तर्हि अस्तु। किं भविष्यति? समाहारः नपुंसके भवति, स नपुंसकमिति नियमे। हम्म, हम्म। अतः ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन अस्य ऋकारस्य ह्रस्वः स्यात्। सत्यं, तर्हि तथा तत्र चेत् ऋत रुत् इति इद्धातोः इत्यनेन कार्यं न भवति। तत्र इर् इति आदेशः न स्यात्। समीचीनम्। सत्यं। अतः एव अत्र कः उपायः उक्तः? हा? येषाम् इतरेतरयोगद्वन्द्वे व्यत्ययेन पञ्चम्येकवचने कृ शब्दस्य धात्वनुकरणत्वेन प्रकृतिपदनुकरणम् इति इति देशात् अत्र ह्रस्व एव कृ अस्ति वा इति एकवारं कन्फर्म् करोतु, ततः वयं व्याख्यानं कर्तुम् इतोपि स्पष्टता भविष्यति। क्षणमेकम्। किं सूत्रमस्ति एतत्? इगुपधज्ञा। इगुपदज्ञा प्रीति। पाठभेदं पश्यन्नस्मि तावदेव। इगुपध अस्तु महोदय। तत्त्वबोध सिद्धान्तकौमुदी तत्त्वबोधिनी
कृ विक्षेपे एव अस्ति न, तत्र कृ इति नास्ति, ह्रस्वः एव अस्ति, ह्रस्वः एव अस्ति। परन्तु कृ कृ अस्ति वा कृ अस्ति वा? ह्रस्व पूर्वं बालमनोरमायां तु कृ इति लिखितम्, अत्र एक तु एक कृ एक क्षणम्, उपरि एव अस्ति महोदय बालमनोरमा। आं महोदय, बालमनोरमामपि पश्यामि। हा पश्यन्तु तत्र कृविक्षेपे पुस्तके तु कृ इति लिखितं, पुस्तके तु दीर्घ एकक्षणम्, पुस्तके अत्र पश्यन्तु, कृविक्ष इत्येव अस्ति, दीर्घोपद एव अस्ति एषः कृः। तर्हि कुत्र दोषः अस्ति दोषः न, तत्त्वबोधनीय? दोषः अस्ति वा न वा इत्यपि दृष्टम्। एषः कथं तथा वदन् अस्ति, एतेनापि लिखितं खलु कृविक्षेपे इति। सत्यं, तर्हि कृ तर्हि कथयति एतेषाम् नाम येषाम् इतरेतरयोगद्वन्द्वे व्यत्ययेन पञ्चम्येकवचने कृशब्दस्य धात्वनुकरणत्वेन प्रकृतिपदनुकरणम् इति अतिदेशात् ऋत्विकः इत्थम् अस्तु। तर्हि अत्र अ, इदानीं वदामि, वस्तुतः एषः कृ इत्येव वक्तव्यः, कृ दीर्घ ऋकारः एव वक्तव्यः इति एकं समाधानम्। अपरं समाधानं किं नाम, अ, तत्र एतेन अत्र कृशब्दः नाम ह्रस्वऋकारः समाहारद्वन्द्वस्थः निर्दिष्टः अस्ति इत्यपि वक्तुं शक्यते, परन्तु तथा न भवितुमर्हति, यतोहि इतरेतरयोगद्वन्द्व इति कथयन् अस्ति सः। अतः इतरेतरयोगद्वन्द्वस्य अन्ते तु दीर्घऋकारः एव भविष्यति। इदानीं पश्यन्तु, तर्हि इदानीम् अग्रिमा जिज्ञासा का अस्ति नाम, अत्र तर्हि इतरेतरयोगद्वन्द्वः ग्राह्यो वा समाहारः ग्राह्यो? यदि तु इतरेतरयोगद्वन्द्वः तदा तु बहुवचनं भवेत्। कथम्? इगुपधज्ञाप्रीकीर्भ्यः, कीर्तिः भवति, यथा गिर् गिर् गृ गृ गिर् शब्दस्य गीर्भ्यः इति भवति। दीर्घः केन सूत्रेण भवति महोदय हलिच तत्र? इति, हलिच इत्यादीनि हलिच हा इति हा स्मृतवती अस्तु। रोरुपदः दीर्घिकः हलिच इत्यादीनि सन्ति। अतः हम्म, अतः इगुपधज्ञाप्रीकीर्भ्यः इति स्यात्। एवं खलु? यदि इतरेतरयोगद्वन्द्वं स्वीकुर्मः, यदि समाहारद्वन्द्वः स्वीकृतः तदा तु तत्र ऋत् इत् धातोः इति न स्यात्। सत्यं। एवं खलु? अतः यदि सत्यं। समाहारद्वन्द्वः स्वीकृतः तर्हि इगुपधज्ञाप्री कृ इत्येव स्थापयति। तत्र अ, पञ्चमी विभक्तेः एकवचने इगुपधज्ञाप्री कुः, प्रीकिरः प्रीकुः, यथा ऋ शब्दस्य षष्ठी एकवचने मातृ मातुः पितृ पितुः, तद्वत् एतस्य एकवचने इगुपधज्ञाप्री कुः इति इति भवति। इति स्यात्। तर्हि कथं सूत्रकारस्य प्रयोगस्य अत्र अस्माभिः निर्वाहः कर्तव्यः? तत्र उक्तवान् व्यत्ययेन, अर्थात् व्यत्ययमपि मया उक्तं खलु, बहुलवत् भवति। आम्। अर्थात् प्रकृते इर् प्रकृते इदादेशं कर्तुं, ऋत् इद्धातोः इत्यनेन इदादेशं कर्तुम् अत्र इतरेतरयोगद्वन्द्वं प्रापयति व्यत्ययः। केवलस्य इदादेशस्य करणाय एव, अवगम्यते खलु? अन्तिमं इदादेश, वाक्यम् हरि ओम्, अन्तिमं वाक्यं पुनः वदतु महोदय वदामि कृपया। वदामि वदामि प्रकृते इदादेशस्य प्रापणाय एव व्यत्ययः इतरेतरयोगद्वन्द्वं तत्र आनयति। एवम्, अस्तु अस्तु। सम्यक्। इदानीम् अयमेव व्यत्ययः एकवचनस्य विधानार्थं तत्र समाहारद्वन्द्वम् अपि प्रतिपादयति।
इति एकः विषयः यदि व्यत्ययः इति उक्तं। समीचीनम्। अस्तु महोदय। अपरम् अहम् अत्र किं पश्यामि, वस्तुतः एतावतः व्यत्ययादिकस्य आश्रयणस्य अपेक्षा न करणीया, गौरवं भवति। अत्र आचार्यः जयकृष्णः वदति किं वदति नाम, एतत् एतत् अग्रिमम् अनुसन्धानं वदन् अस्मि। अस्तु, भवतः व्याख्यानमपि लेखिष्यामः तत्र। एतत् यदि भवद्भिः अत्र बलम् अनुभूयते चेत् गृह्णन्तु, अन्यथा त्यजन्तु। तत् किं वदति आचार्य जयकृष्णः, किं वदन् अस्ति अत्र, इतरेतरयोगद्वन्द्वः एव स्वीक्रियताम्। इतरेतरयोगद्वन्द्वस्य स्वीकारे एकवचनम् आर्षं स्वीकुर्वन्तु, यथा उदाहरणाय ष्टुनाष्टुः इति सूत्रमस्ति, सम्यक्। इदानीं तत्र ष्टुनाष्टुः इति भवति। ष्टुः इत्यत्र यदि तु इतरेतरयोगद्वन्द्वः स्वीकृतः ष्टुः इत्यत्र, तर्हि शच टुश्च ष्टू इति भवेत्। गुरुः गुरु इतिवत् द्विवचनं सत्यं, भवेत्। द्विवचनमस्ति किल। अस्तु। परन्तु तत्र तु एकवचनं प्रयुञ्जते, ष्टुः इति। ष्टुः एव अस्ति, पुनश्च सत्यम्। एकवचनं यदि प्रयोक्तव्यं तर्हि तु समाहारः नपुंसकलिङ्गे भवति खलु। कथं ष्टुः इति विसर्गः गुरुवत् पुल्लिङ्गे तत्र निर्दिश्यते, तद् तु न, नपुंसकलिङ्गं भवेत्, ष्टुनाष्टु इति भवेत्। सत्यं। तर्हि तत्र तत्र वद वधू न, कस्य मधुशब्द नपुंसकलिङ्ग, मधुशब्द मधुशब्द, मधुशब्द। मधुशब्दवत् स्यात्। तर्हि तत्र उभयथापि व्याख्यानं क्रियते। किम् अर्थात्, यदि तु अत्र इतरेतरयोगद्वन्द्वः स्वीकर्तव्यः, कुत्र शच टुश्च, तर्हि एकवचनम् आर्षं ग्राह्यम्। इतरेतरयोगद्वन्द्वे कदापि एकवचनं न भवति, तथापि तत्र एकवचनम् आर्षं ग्राह्यम्। आर्षप्रयोगात् साधुत्वं तस्य ग्राह्यम्। यदि वा समाहारद्वन्द्वः स्वीकर्तव्यः, तदा पुंस्त्वम् आर्षं ग्राह्यम् इति तत्र समाधीयते, समाधानं क्रियते। अवगतम्? अस्तु अस्तु, अवगतं महोदय। तद्वत् अत्रापि आचार्य जयकृष्णः किं कथयति यत् मास्तु भोः व्यत्ययादिकं तावत् किमर्थं वृथा, इतरेतरयोगद्वन्द्वः एव गृह्यताम्। तादृशेतरेतरयोगद्वन्द्वे सति एकवचनम् आर्षं गृह्णातु, कः क्लेशः। ऋषेः प्रयोगः एव खलु तत्र निर्वाहणीयः। अतः एकत्र व्यत्ययं पुनः समाहारः, एकत्र एकं कार्यं कृत्वा इतरेतरयोगद्वन्द्वत्वं पुनः तस्य एकवचनमपि तत्सर्वं, कदाचित् अस्य विवक्षा एषा एव स्यात् इति अहं चिन्तयामि। यतः समाहारद्वन्द्वोऽपि अत्र ग्राह्यः इति सः एषः न कथयन् अस्ति, परन्तु अत्र स्पष्टतार्थम् एतेन लेखनीयं। किम्, इतरेतरयोगद्वन्द्वः यदि ग्राह्यः, इतरेतरयोगद्वन्द्वः तु वस्तुतः अत्र ग्राह्यः एव भविष्यति, सः पक्षः तु निरपवादः अस्ति। किमर्थम् इति चेत् इत्थं न भविष्यति अन्यथा, केन ऋत धातुः इत्यनेन। सत्यं, तत्र अतः इतरेतरयोगद्वन्द्वे सति एकवचनम् अत्र आर्षं ग्राह्यम् इति एतेन अत्र स्पष्टतार्थं वस्तुतः लेखनीयं। न लिखितवान्, पूर्वं कदाचित् एतादृशः विचारः बहवः प्रवृत्ताः स्युः इति स्यात्, परन्तु अत्र तदेव इति तु ममपि भाति, व्यत्ययादिकं सर्वम् आश्रयणीयं वा, का वा अपेक्षा अस्ति। अपि च अवगतं वा? आम् आं महोदय, अवगतम्, उत्तममस्ति। आचार्य जयकृष्णस्य मतमपि अवगतम्। अस्तु, तदपि महाभाष्यकारः अत्र किं कथयति एकवारं चिन्तयन्तु। पश्यामः। युगपदेभ्यो किं महाभाष्यकारः अत्र किमपि न कथयति। एते नव्याः एव अत्र पाण्डित्यं प्रदर्शयन्तः सन्ति। अतः अहं वदामि अत्र एतत् त्यक्तव्यं। किमर्थं व्यत्ययादिकं सर्वं, का वा अपेक्षा अस्ति। व्यत्ययः तु बहुत बड़ी चीज है, तस्य अत्र आश्रयणेन किमपि गौरवं न करणीयं, साक्षात् वक्तव्यम्। इतरेतरयोगद्वन्द्वः स्वीकरणीयः, ततः एकवचनम् आर्षं, समाप्तः विषयः।
खलु मान्यः। अस्तु अस्तु। बालमनोरमाकारः अत्र किमपि बुद्धिं न कृतवान् खलु। एकक्षणम् इत्यस्य गिरिति लेखनं तावदेव उक्तवान्। अस्तु समीचीनम्, एषः उत्तमं कृतवान्। यतः एतादृशं व्याख्यानं सर्वमपि द्वन्द्वात् पञ्चमी कित्वं तद् येषां गुणनिषेधार्थं। कः द्वन्द्वः इति नोक्तवान् चतुरः। समाहारो वा इतरेतर वा इति आम् आम् द्वन्द्वात् पञ्चमी सा चुपचाप आंखें बंद करके चलो जी आगे। अन्यथा अत्र तेन पञ्चशः पङ्क्तयः इतोपि लेखनीयः भविष्यन्ति स्म। कः द्वन्द्वः, किमर्थं द्वन्द्वः, किमर्थं न द्वन्द्वः इत्यादि। परन्तु एषः सम्यगेव लिखितवान्। यः आरम्भात् बालमनोरमां पठितवान् अस्ति एतावता, सः अवगमिष्यति यत् किमर्थम् अत्र बालमनोरमाकारः वासुदेवदीक्षित महोदयः शॉर्टकट कृतवान्। यतः अत्र यद् वक्तव्यम् एतादृशस्थलेषु सूक्ष्मतया यद् वक्तव्यं तद् एषःष्टुनाष्टुः इत्यादौ उक्तवान् अस्ति। अतः न उक्तवान् यत्ष्टुनाष्टुः इत्यत्र तदेव उक्तवान् यत् मया अधुना भवतां पुरतः उक्तं। न श्रूयते महोदय, किमपि उक्तवान् वा? एवं भवती लास्ट् वाक्यं किं श्रुतवती तद् वदतु। हा, बालमनोरमायां तत्र शृणाष्टुः इत्यस्मिन् यः उक्तवान्, यः विवरणम् उक्तवान् तदेव अस्ति अत्र स्वीकर्तुं शक्नुमः। तदेव नाम अत्र वस्तुतः बालमनोरमाकारः अत्र विस्तरेण किमर्थं नोक्तवान् इति चेत् आम् आम् सत्यम्। श्रूयते वा, इतोपि श्रूयते खलु? श्रूयते महोदय, सम्यक् श्रूयते। समीचीनं इति चेत् अत्र यद् वक्तव्यं तत् सः ष्टुनाष्टु इत्यादिषु पूर्वं विस्तरेण उक्तवान् अस्ति इति भावः। अवगतम्। तथा अतः यः एतावता बालमनोरमां शृण्वन् आगच्छन् अस्ति, सः अवगमिष्यति अत्र अत्र किं फण्डा अस्ति, किं लोचा अस्ति, अथवा कः सिद्धान्तः, अथवा कथम् अत्र समन्वयनं करणीयम् इति सः अवगमिष्यति। तत्त्वबोधिन्यां तु किञ्चित् अतिरिक्तः एव प्रयत्नः दृश्यते, अनपेक्षितः इति मम भाति, अग्रे न ज्ञायते विद्वांसः प्रमाणे। अस्तु मान्यः, तर्हि अग्रे गच्छामः। अस्तु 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 महोदय। अग्रे अधुना किं कथयति, वासरूपविधिना णुल्त्रिचावपि इति। वासरूपविधिः भवद्भिः पठिताः अस्ति। वासरूपो स्त्रियाम् इत्यनेन। अतः तदेव अस्मिन् धात्वधिकारे असरूपः प्रत्ययः विकल्पेन बाधकः भवति इति पठितमेव अस्ति। कस्य विकल्पेन बाधकः भवति? उत्सर्गस्य विकल्पेन बाधकः। अत्रापि सा एव स्थितिः अस्ति। णुल्त्रिच् इति एतौ द्वौ यौ प्रत्ययौ, तयोः एषः अपवादः। कः? कः इति। क इति प्रत्ययः। समीचीनम्। अनयोः च रूपभेदः अस्ति। णुलः त्रिचः च यद्रूपम् अस्ति तस्मात् भिन्नम् इदम् अस्ति। क प्रत्ययः एषः भिन्नः अस्ति। अतः कप् प्रत्ययस्य प्रवृत्तिः अत्र विकल्पेन भवति इति भावः तावत्। नाम कप् प्रत्ययः णुल्त्रिचोः विकल्पेन नाम तत्र सत्यं विकल्पेन बाधकः भवति। अतः पक्षे णुल् अपि भवति, त्रिचः अपि भवति। णुलः पक्षे क्षेपकः इति क्षिप् णुलः अवशिष्टः ऊ स्थाने अकादेशः क्षिप् अक पुनः पुगन्तलघुपदस्य चैतन्येन लघुपदगुणः भवति। क्षेप अक क्षेपक विभक्तिकार्ये कृते सति क्षेपकः इति सिद्धं भवति। ततः क्षेप्ता क्षिपतृच् लघुपदगुणः। अत्र लघुपदगुणस्य निषेधार्थं यत्किमपि निमित्तं नास्ति। अतः क्षेप्ता इति रूपमपि सिद्धं भवति। अवगतं मान्यः?
महोदय तत्र णुतृचौ इति अधिकारे अस्ति इति मत्वा किल अधिकारेण न तदेव धातु अधिकारे एव अस्ति। णुतृचौ इति अधिकारसूत्रमस्ति वा किं सूत्रमस्ति अधिकारसूत्रं नास्ति, अधिकारसूत्रं नास्ति, विधिसूत्रमस्ति। धातोरेते स्तः विधिसूत्रमस्ति। तर्हि णुतृचौ एव किमर्थं भवेत् अन्ये प्रत्ययः अपि भवितुम् अर्हति किल यदि अन्यः कोऽपि असरूपः प्रत्ययः अस्ति हम्म, सः अपि भवितुम् अर्हति। तादृशः कः अस्तु इति द्रष्टव्यम्। अस्तु समीचीनं महोदय समीचीनम्। समीचीनं महोदय तर्हि अग्रे गच्छामः। आम् आम् महोदय अग्रे सूत्रमस्ति आतश्चोपसर्गे इति। एतस्य सूत्रस्य पदच्छेदं पश्यतु। आतः इति पञ्चमी विभक्तेः एकवचनान्तं भवति पदम्। च इति भवति अव्ययम्। उपसर्गे इति भवति सप्तमी विभक्तेः एकवचनान्तम्। अत्र इगुपधज्ञा प्रीकिरः कः इत्यतः क इति धातोः प्रत्ययः परश्च एते अधिकाराः सम्बध्यन्ते। तत्र आतः इति धातोः विशेषणं भवति मान्यः। अत्र अवधानं कर्तव्यम्। आतः इति धातोः विशेषणम्। अतः येन विधिस्तदन्तस्य इत्यनेन सूत्रेण तदन्तविधिः भवति। अतः सूत्रार्थः भवति यत् आकारान्तात् धातोः कप् प्रत्ययः भवति उपसर्गे सति। नाम उपसर्गः अपेक्षितः, तदनन्तरं कश्चन आकारान्तः धातुः भवतु, ततः कप् प्रत्ययः भवति इति भावः। एतेन तु लाघवेन सूत्रार्थः कः स्यात्। तर्हि आकारान्तः यः धातुः तस्मात् उपसर्गे सति कप् प्रत्ययः भवति इति सूत्रस्य अर्थः। श्रूयते वा मान्यः? श्रूयते श्रूयते समीचीनम्। किमर्थम् इदं सूत्रम् आरभ्यते इति कथयति। किं कथयति? स्याद्व्यध इति णस्यापवादः। एकं सूत्रम् अस्ति स्याद्व्यधासृसंसर्वतीर्ण। पश्यन्तु। अत्र पश्यन्तु। स्याद्व्यधासृसंसर्वतीर्णवसावहृदिश्लिश्वसश्च इति। एतत् सूत्रं किं कथयति? श्यैं प्रवृत्तिभ्यः नित्यं णः स्यात्। अस्य विस्तरेण अर्थं पश्यन्तु। श्यैं इति धातुः आकारान्ताः च ये सन्ति धातवः तेभ्यः शी आ व्यध एवं छेद पदच्छेदः अस्ति। श्यै आ व्यध आकारान्तः अपि धातवः सन्ति अत्र। पुनश्च व्यध आश्रु संश्रु अतीर्ण अवसा अवहृ लिह श्लिष श्वस एतेभ्यः धातुभ्यः कः प्रत्ययः भवति? णः प्रत्ययः भवति। एतत् सूत्रं वयं पठिष्यामः। समीचीनम्। तर्हि आकारान्ताः नाम अपि अत्र निवेशः वर्तते, परन्तु केचन आकारान्ताः धातवः सन्ति येभ्यः एषः णप्रत्ययः नापेक्षितः। मान्यः क्षणमेकम्, अहम् अग्रिमकक्षायाः स्मारकं स्थापयित्वा गच्छामि समूहे। संस्कृत संभाषण
स्थापितम्। अस्तु, पुनः आगच्छामि। हा, प्रकृतमनुसरामः। मन्ये मम शब्दः श्रूयमाणमस्ति। केचन आकारान्ताः धातवः सन्ति, तेभ्यः पूर्वं यदि उपसर्गः भवति तदा णप्रत्ययः अपेक्षितः, कप्रत्ययः एव अपेक्षितः। आम्, यदा उपसर्गः न भवति तदा स्याद् व्यधः इत्यादि सूत्रं णप्रत्ययं करोतु नाम क्लेशः नास्ति। अतः उपसर्गे सति आकारान्तेभ्यः धातुभ्यः णप्रत्ययः न भवतु, कप्रत्ययः एव भवति। यद्यपि कप्रत्ययस्य अपि अ एव अवशिष्यते, णप्रत्ययस्य अपि अ एव अवशिष्यते। तर्हि किमर्थं न आकारान्तेभ्यः धातुभ्यः णप्रत्ययः एव भवतु इति चेत् तथा न, कप्रत्ययः एव अपेक्षितः। यतः णप्रत्यये सति अनिष्टं रूपं भविष्यति। एकम् उदाहृत्य पश्यामः, तदा स्पष्टता भविष्यति भवतां। यथा सुग्लः इति अस्ति। सुग्लः इत्यत्र सु उपसर्गपूर्वकः ग्लै इति धातुः भवति मान्यः। ग्लै हर्षक्षये, हर्षस्य क्षयार्थे एषः धातुः भवति। सु ग्लै क प्रत्ययः समीचीनम्। वस्तुतः ततः अपि पूर्वं, कप्रत्ययादपि पूर्वम् अत्र एकं कार्यं करणीयम्। आदेच उपदेशेषिति इत्यनेन ग्लै एतस्य ऐकारस्य आकारादेशः कर्तव्यः। सुग्ला इति जायते। आत्वं यदा भवति तदनन्तरं वयम् अत्र यथा आकारान्तः सम्पादनीयः खलु धातुः, कप्रत्ययः पूर्वं न भवितुमर्हति। अतः आदौ आदेच उपदेशेषिति इत्यनेन ऐकारस्य आकारादेशः करणीयः। आकारादेशः यदा जातः तदा आकारान्तः एषः धातुः सम्पन्नः। आकारान्तात् तस्मात् धातोः कप्रत्ययः भवति, उपसर्गः अपि अस्ति सु इति। अतः सुग्ला क एतस्य अवशिष्यते अ, सुग्ला आ। सुग्ला अ इति अवस्थायां तत्र आतो लोप इति च इत्यनेन सूत्रेण आकारस्य लोपः भवति। तदर्थम् आतो लोप इति च एतस्य सूत्रस्य अर्थः अत्र अवधेयः मान्यः। तदा एव स्पष्टता भविष्यति। आतो लोप तदर्थं कित् अथवा ङित् परतः अपेक्षितं। पश्यन्तु, इति अजादौ आर्धधातुके ङिति च, आर्धधातुकः ङित् अपि परतः अपेक्षितः। सम्यक्। तर्हि अत्र सः ङित् कः अस्ति? सः ङित् क प्रत्ययः अस्ति, अतः आकारस्य लोपः भवति। तर्हि सुग्ल आ क्षन्तव्यं, सुग्ल सुग्ल, तथा सुप्रत्ययः सुग्लः इति रूपं सिद्धं भवति। समीचीनम्। इदानीम् अत्र यदि णप्रत्ययः स्यात् तर्हि सुग्लः इति रूपं न स्यात् मान्यः। कथं? णप्रत्ययः न तु कित् अस्ति न च ङित् अस्ति, अर्थात् आतोलोप इति च इत्यनेन धातोः आकारस्य लोपः न भविष्यति। आकारस्य लोपः न भविष्यति तर्हि स्थितिः भविष्यति सुग्ला अ नाम णप्रत्ययस्य अ इति अवशिष्यते। ततः आतो युक्चिण् कृतोः इत्यनेन सूत्रेण अत्र युगागमः स्यात्। युगागमे सति सुग्लाय असुग्लाय इति अनिष्टं रूपं स्यात्। अपेक्षितं तु सुग्लायः सुग्लः इत्येव। युगागमः केन सूत्रेण भवति? आतो युक्चिण् कृतोः। पठितं वा? न पठित इतः पूर्वं पठितम् अस्ति तत्। कौमुद्यां पठितमस्ति, अस्माभिः न पठितं स्यात्, भवद्भिः न पठितं। न पठितम्। अस्तु, तत् सूत्रमपि एकवारं दर्शयति वा महोदय? दर्शयामि। आतो युक्चिण् कृतोः इति अस्ति। पश्यन्तु किं कथयति। आकारान्तस्य अङ्गस्य चीणि, चिणः प्रसङ्गः नास्ति, कृतः प्रसङ्गः अस्ति। णिति, पश्यन्तु, णप्रत्ययः तादृशः अस्ति यः णित् अपि अस्ति कृत् अपि अस्ति, अतः युगागमः स्यात्। यथा दायकः, अत्र दा णुल् दा अक, आतो युक्चिण् कृतो इति पठितम् इति स्मरामि पूर्वम्। अत्र
कृतप्रकरणेव पठितमिति स्मर। कुत्र पठितं? कौमुदी 2761। अधुना किं सूत्रं चेत्? हा, पठितं पठितं, प्रायः पठितम्। अत्रैव कृतप्रकरणे एव पठितम्। एवं खलु? तर्हि अत्र एकक्षणं, पठितं न वा? अधुनैव ज्ञास्यते। तपोनुतापे च आतो युक्तकृतोः न न पठितं, न पठितं मम। पूर्वं कुत्रचित् पठितमस्ति, अत्र कृतप्रकरणे न पठितम्। अस्तु, न पठितं चेत् पश्यन्तु। अत्र चीणि नाम चीणि परतः अपि कृति ङिणिति च, नाम तादृशः कृत्प्रत्ययः परतः भवति, यः ङिणिति भवति, तादृशः परतः। अतः अत्र युगागमः प्राप्तः भवति, सः नापेक्षितः इति। स्पष्टं मान्यः? आं महोदय, स्पष्टमस्ति। साक्षात् विचारः प्रज्ञः इत्यत्रापि अस्ति। प्रज्ञा क आतुलोपि इति च, प्रज्ञ प्रज्ञ, अत्रापि णप्रत्ययं प्रबाध्य क प्रवर्तते, अन्यथा प्रज्ञायः इति अनिष्टं रूपं स्यात्। सम्यक्। अत्र केऽपि प्रश्नाः यदि स्युः, भवन्तः अग्रिमपाठे पृच्छन्तु। अद्य मह्यं क्षमां यच्छन्तु, यतः मम 8:05 तः अन्या काचित् कक्षा अस्ति सम्भाषणस्य, अधुना मान्यः। अतः अस्तु मङ्गलं महोदय, मङ्गलं कुर्मः। अस्तु अवश्यम्। ॐ विश्वानि देव सवितर्दुरितानि परासु वा, यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति जनैर्पुण्यैर्महर्षिभिः हरिवन्तोष्टुयमानोऽप्यगुणो विभुञ्जयतेतराम्। पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्ययार्थविचिन्ते तृतीयाध्यायगोचराः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्यास्य 12 एष पाठः सम्पन्नतां गतः। अग्रिमे पाठे पुनः अग्रिमं विषयमादाय उपस्थाः पश्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः श्रोतृभ्यः।